सर्वेभ्यो सर्वेभ्यो नमस्ते ध्रुवेभ्याहि नमो नमः स्वाहा। ईशान सर्वविज्ञान ईश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्माधिपति ब्रह्मो शिवो मगे अस्त सदा शिवो मे नमो नमः स्वाहा। ओम श्री महाअग्निमूर्ताय इदं नमः स्वाहा। ईशान सर्वविज्ञानां ईश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्माधिपति ब्रह्मो शिवो मगे अस्त सदा शिवो मे नमो नमः स्वाहा। ओम श्री प्रेम कृष्णाय गोविंदाय गोपीजनवल्लभाय पराय पुरुषाय परमात्मने परे कर्मणे शस्त्राणि शस्त्राणि शंकर शंकर वृत्तयोर्मोक्षय मोक्षय। ओम नमो भगवते महासुकृष्णाय तीन्द्रे सर्वक्षोभणाय कुम्भट्वरञ्जोदसे वरं ब्रह्मणे नमो नमः स्वाहा। ओम अघोरेभ्यो घोरेभ्यो घोरघोरेभ्य सर्वेभ्यो सर्वेभ्यो नमो नमः स्वाहा। यसाय कुबेराय वैश्रवणाय धनदानि सुपदये धनदानि सुपूर्णमे एकवाहि स्वाहा। ईशान सर्वविज्ञान ईश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्माधिपति ब्रह्मो शिवो मगे अस्त सदा शिवो मे नमो नमः स्वाहा। ओम षण्णोमित्र सुवर्ण सन्नोत्करिम सन्नहिन्द्रो विश्वदिः सन्नोत्करुक्रम नमो वायु सुमेव प्रत्यक्षं वदिष्यामहे सुतं वदिष्यामहे सत्यं वदिष्यामहे हिरण्यनामवदो तद्दारमवदो अवदनामवदवक्तारा। ओम शान्ति शान्ति शान्तिः। ओम पंचमे पंचमे प्रपंचमे पंचमे पांचमे सोगणंचमे वक्त्रंचमे त्रिगंचमे वस्यंचमे गसंचमे भगंचमे त्रिपंचमे यत्तासने दत्तासने सेवंचमे अयक्पंचमे अनमगंचमे जीवादंचमे दीर्घायुपंचमगे। ओम शान्ति शान्ति शान्तिः। ओम आदित्याय सोमाय मंगलाय च गुरु शुक्र शनिभ्ये च राघवे केतवे नमो नमः स्वाहा। अस्मिन् अतिदेवता प्रख्यातिदेवता सहितं आदित्यादि नवग्रहमण्डलदेवताभ्यो नमो नमः स्वाहा। अस्मिन् मण्डले अतिदेवता प्रख्यातिदेवता सहितं आदित्यादि नवग्रहमण्डलदेवताभ्यो सकलदोषे निवारणं सिद्धिरस्तु। ओम कण्दिष्टि वरदृष्टि मयूरदृष्टि सकलपद दृष्टिदोष निवारणं सिद्धिरस्तु। अस्य नमः देवताध्यायामि पूर्णावुत्तमां ज्योतिः। लक्ष्मीगणपतमूर्ताय ஆலயத்தில் வேண்டோருக்கு வேண்டிய வரங்களையோ அதை வந்து நம்ம பிரார்த்தனை வேண்டிக்கோங்க. இந்த தினத்தில் பௌர்ணமி இன்னைக்கு இந்த வழிபாடு எல்லாம் செய்கிறோம். வழிபாடு எல்லாம் இருக்கிறது பரிபூர்ணமாக என் குடும்பத்துக்கும் உறவினர்களுக்கும் என் குணமக்களுக்கும் பெண்மக்களுக்கும் நல்ல சகல செல்வமும் தந்திரட்டும் நல்லாருக்கும் இருக்கோங்க. அஸ்யாம் மகாதேவதாப்ய மகாவீரமாட்சிபிகாயத்யாயாமி பூர்ணாகுதகே உச்சமாம் ஜோதிகே பூர்ணோவை பூர்ணாகுதி பூர்ணபூர்ணக்ஷமநாதகே பூர்ணாகுச்சமாம் ஜோதிகே பூர்ணாகுதிகி ஓம் ஷட் स्वाहा। ओम श्रीं क्रीं सुमः पूर्णागुक्षमां ज्योतिः ओम षट् स्वाहा। ओम श्री महात्रिमूर्ताय नमो नमः यस्व। ओम भूर्भुवस्व ओम भुवस्व ओम भूर्भुवस्व ओम भूर्भुवस्व दक्षिणेन्द्रियं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् स्वाहा। निवेद्यं निवेदयामहे। स्वाहा वेद्यं समर्पयामि अग्निमूर्धानि स्वाहा ओम भूर्भुवः स्वः ओम अग्निमूर्धानि नमो नमः स्वाहा ओम ऊर्ध्वबलसमायुक्तं ताम्बूलं निवेद्यं निवेदयामहे ओम ऊर्ध्वबलसमायुक्तं नागवल्लेलं कस्तूरपूर्णसंयुक्तं ताम्बूलं सर्वशान्ति सर्वसिद्धि सर्वमेव वेदान्तरि सर्वं जयति कर्पूर नीराजनं समर्पयामि संयोजितं समर्पयामि ओम वन्दे समुमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे वसुनापतिं वन्दे सूर्यशान्तभक्तिनगणं वन्दे मुकुन्दप्रियं वन्दे कृष्णाश्रीन्द्रवरदं वन्दे शिवं शङ्कर महाकृष्णदेवताभ्यायामि आवाहनमावाहयामि स्थापयामि पूजयामि कल्पयामहे ओम श्री महा वीरमातृभ्याय अग्निमूर्तागे आवाहन स्थापन सन्निधान सन्निरोधन दिग्बन्धन अवबुन्धित दानक्रिये देनमुद्रा समर्पयामहे ओम धूमात्रादनानगे ओम शान्तिं सुगन्धं सुनावरं आग्नेयं सर्वदेवानां ध्रुवोऽयं तमेव धूमात्रादयामहे ओम सात्यं सर्वस्य अन्यायोजितमया त्रिकामं त्रिलोक्य इन्द्रापहं अद्यं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः हस्तं समर्पयामि ओम भूगीवनसमायुक्तं नागवल्लेलं कपूर्णपूर्णसंयुक्तं ताम्बूलं मृदोष्णामः निवेद्यं निवेदयामहे ओम सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते ओम श्रीं श्रीं महा वीरमातृशिवाय महाकर्पूर नीराजनं समर्पयामहे ओम या देवी सर्वभूतेषु वीरमातृरूपेण समस्थितः नमस्तस्मै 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 नमो नमः रक्षान्धारयामि रक्षान्धारयामि धनं धान्यं पशुमुक्तिलाभं सदसं।